श्रीगुरुभ्यो नमः। हरि ओम गणानां त्वा गणपतिं हवामहे कविं कवीनां मुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीपते धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरि ओम। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषत्तद्विश्वोपजीवते पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मघोषप्रदेकाशकं हृदयं चाप्यधोमुखम् अधो निश्चापितस्यान्तेनाभ्यामुपरि तिष्ठते लालमालाकुलं भाति विश्वस्याहितनं महत् सन्ततगं शिलाभिस्थूलं भत्याघोषसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महालग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभग्रवचन् तिष्ठन्नाहारमजरः कविः तिर्यगोर्धुमदश्याहीरश्मयस्तस्य सन्तता सन्धावयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्धुल्लेखे भवाश्वरः एवारुशूकवत्तन्वे पीताभास्वत्यणुपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र सोऽक्षरः परमेश्वराढ हृदगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् तमोमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं उदामृतत्प्रशेषाणः यदन्नेनातिरोहति एतावाणस्य महिमा अतोऽध्यायागश्च पूरुषः आदोऽस्य विश्वभूतानि कृपादर्श्याममृतं दिवे कृपाधूर्तौ दह्येत्पुरुषः आदोऽस्येहाद्भवात् पुनः ततो विश्वं विक्रामद् शासनानशने अभि तस्माद् विराडजायत विराजो अधिपूरुषः सजातो अत्यरिश्चः पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वदः वसन्तो अस्यासीदाध्यम् ग्रीष्मयद्मत्सरद्दभिः सप्तास्यासन् परितयः त्रिःसप्तक्समिदकृताः देवा यत्यज्ञन्तन्वानाः अभक्षन् पुरुषं दशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यार्षियश्च ये तस्मादिज्ञात् सर्वौदः संवृतं बृहदाध्यम् अशोकश्चागश्चक्रे वायव्यान्
आरण्यान् ग्राम्यांश्च ये तस्मात् यज्ञात् सर्वोदः रचः सामानि जग्जुरे छन्दागुंसि जग्जुरे तस्मात् यजुस्तस्मानजायत तस्मादश्वा अजायन्त एकेशो भयादतः कामोह जग्जुरे तस्माज्जाता अजावयः यत्पुरुषं व्यततुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु भूरूपादा उच्छयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य त्वैश्चः अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यामासिदन्तरिक्षम् शेष्णोऽध्यौ समवर्तत अभ्यां भूमिर्दिशस्तोत्रात् तथा लोकागम् अकल्पयन् एताहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा बिबधन यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशस्ततस्रजः तमेवं विद्वान्नमृत इह भवते अन्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् एहनागम् महिमानः सृजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्बोध पृथिव्यैरसाक्ष विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेदे तत्पुरुषस्य विश्वमाजानमग्रे यथाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान्नमृत इह भवते अन्यः पन्था विद्यते हनाय प्रजापतिश्शर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीर्चेनां पदमिच्छन्ति वेदसः यो देवेभ्यः दपते यो देवानां पुरोहितः ऊर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मय ऋचं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसेः ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् नमुं मनिषाणाम् सर्वं मनिषाणाम् यच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवीर्स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् तन्नोऽस्तुद्धिपते सञ्चतुष्पते ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 गुरुभ्यो नमः हरिः ओम्
त्रिपुर सुंदरी माँ अंबदया सागरी माँ सुंदरी माँ अंबदया सागरी माँ त्रिपुर सुंदरी माँ अंबदया सागरी
सागरी माँ विभूषित भवानी कृष्ण कन्हैया कृष्ण कन्हैया कृष्ण कन्हैया कृष्ण कन्हैया कृष्ण कन्हैया नंद कुमार कन्हैया श्याम कन्हैया मधुसूदन साई कन्हैया साई कन्हैया मधुसूदन साई कन्हैया मधुसूदन साई कन्हैया कृष्ण कन्हैया कृष्ण कन्हैया नटवर नंद कुमार कन्हैया नंद कुमार
कन्हैया कृष्ण कन्हैया भजो मन राम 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 भजो मन केशव भजो मन माधव भजो मन यादव भजो मन राम पांडुरंग श्रीरंग भजो मन राम भजो मन मुकुंद भजो मन गोविंद भजो मन आनंद भजो मन राम पांडुरंग श्रीरंग भजो मन राम पांडुरंग श्रीरंग भजो मन स्मरणं श्री गुरु शरणं स्मरणं श्री गुरु शरणं आईस शरणं श्री गुरु शरणं शरणं साई शरणं
राधे श्याम सीताराम बोलो जय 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 राधे श्याम मनवा बोलो जय सीताराम बोलो जय राधे श्याम जय सीताराम बोलो जय राधे श्याम सीताराम बोलो जय राधे श्याम सीताराम बोलो जय राधे श्याम जय सीताराम बोलो जय राधे श्याम समस्त लोका सुखिनो समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु ओम शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी।